विघ्नस्यजायते अस्य देवदेवोत्तमस्य देवता सार्वभौमस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य ओम श्री महागणाधिपतये नमो नमः। अस्मिन् बिम्बे अस्मिन् कुम्भे ओम भूर्भुवस्सुवः महागणपतिदेवतामावाहयामि स्थापयामि पूजयामि यजमानस्य अभिमुखीकरोमि। ओम श्री महागणपतिदेवता परब्रह्मणे नमो नमः। ध्यायामि ध्यानं समर्पयामि अक्षेन्द्रपूजयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखारविन्दे आचमनीयं समर्पयामि स्थापयामि स्नानं समर्पयामि। ओम आपोहिष्ठामयामवस्थानवोध्ये धातरामहिरणाय चक्षुषे योमस्यवतमोरसस्तस्य पाजायते जनः उषतीरिव मातरः तस्मादो अरङ्गमामवो यस्य क्षया इदन्वद आपो जन यथा जनः। ఓం శ్రీ మహాగణపతి దేవతా నీళ్ళు ప్రోక్షణ చేస్తాం సార్ महागणपति देवता परब्रह्मणे नमो नमः। पंचामृतस्नानं समर्पयामि। ओम आप्यायस्व समेते विश्वतस्वावृष्टिं भवावाजस्य संगते क्षीरेण स्थापयामि धरित्रावण्णो अकार्षं जिष्टोरस्य वाजनः सुरभिनो मुखागरतु प्राणायो